दुर्विशाल गुण सिंधुरपीह लोके बिंदुयते विघटितो न करोति किंचित् सत्संहतिं घटयितुं जननं यदीयं तंकेशवं मुहुरहं मनसा स्मरामि भव्यं वपुस्मितमुदारमुदग्रमोजः सस्नेहगद्गदवचो मधुरं हितं च वात्सल्यपूर्णममलं हृदयं यदीयं तंकेशवं मुहुरहं मनसा स्मरामि संघे कलौ भवति शक्तिरिति प्रसिद्धं जानाति हिन्दुजनता न तु तत्कथञ्चित् सम्यग् विनेतुमिह तद्धुतवान् वपुर्यः तंकेशवं मुहुरहं मनसा स्मरामि क्षुद्रं न किञ्चिदिह नानुपयोगि किञ्चित् सर्वं हि संघटितमत्र भवेत्फलाय इत्थं जनं विनयति स्म निरन्तरं यः तंकेशवं मुहुरहं मनसा स्मरामि आर्यक्षितेरिह समुद्धरणाय दास्यात् दास्यामि देहमिह संघटनां विधातुं निश्चित्य भीष्ममचरत् सततं व्रतं यः तंकेशवं मुहुरहं मनसा स्मरामि यो डाक्टरेति भिषजां पदमादधानो विज्ञातवान् भरत भूमिरुजां निदानम् संघौषधं समुदपादि नवञ्जयेन तंकेशवं मुहुरहं मनसा स्मरामि एको बहु किल भवेयमितीश्वरेच्छा सैवा भवत् सततमेव परायदन्तः एकश्च यो विहितवानिह संघसर्गं तंकेशवं मुहुरहं मनसा स्मरामि ऐषं हि कार्यमिदमित्यवगत्य सम्यक् संघक्रतौ घृतमिवार्पयदायुराज्यम् यो जीर्णदेहमजहान्नवतां समेतुं तंकेशवं मुहुरहं मनसा स्मरामि अष्टकं केशवस्येदं प्रातर्नित्यं पठन्ति ये संघकार्येन काठिन्यं तेषां भवति कर्हिचित्